त्रिदलं त्रिகுணாகாரம் திரிநேத்ரஞ்ச திரியாயுதம் பில்வாஷ்டகம் சொல்ல வருகிறார் ரமேஷ் வெங்கட்ராமன் அவர்கள். கேட்கலாம், கேட்டு மகிழலாம். நன்றி, நன்றி, வணக்கம். त्रिदलौ त्रिगुणाकारौ त्रिनेत्रं च त्रियायुधौ त्रिजन्मपापसंहारं एकबिल्वौ शिवार्पणौ त्रिशाज्ञै बिल्वपत्रच्च अचित्रै कोमले शुभै तव पूजं करिष्यामि एकबिल्वौ शिवार्पणौ। कोटिकल्या महाधानं तलपर्यतकोटयः काञ्चनं शीलधानेन एकबिल्वौ शिवार्पणौ। काशीक्षेत्रनिवासाञ्च कालभैरवदर्शनौ प्रयागे माधवं दृश्य एकबिल्वौ शिवार्पणौ। इन्दुवारे व्रतं स्थित्वा निराहरो महेश्वरः नक्तम् हौष्यामि देवेश एकबिल्वौ शिवार्पणौ। रामलिङ्गप्रतिष्ठा च वैवाहिककृतं ततः तटकानि च सन्धानम् एकबिल्वौ शिवार्पणौ। अखण्ड बिल्वपत्रञ्च आयुतं शिवपूजनौ कृतं नाम सहस्रेण एकबिल्वौ शिवार्पणौ। उमया सह देवेश नन्दी वाहनमेव च भस्मलेपान सर्वाङ्गम् एकबिल्वौ शिवार्पणौ। सालग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रस्य एकबिल्वौ शिवार्पणौ। दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतः कोटिकन्या महाधानं एकबिल्वौ शिवार्पणौ। बिल्वाणां दर्शनं पुण्यं स्पर्शनं पापनाशनौ अघोरपापसंहारं एकबिल्वौ शिवार्पणौ। सहस्रावेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटिनां एकबिल्वौ शिवार्पणौ। अन्नदानसहस्रेषु सहस्रोपनयनं ततः अनेकजन्मपापानि एकबिल्वौ शिवार्पणौ। बिल्वासोत्रमिदं पुण्यं ये पते शिवसन्निधौ शिवलोकमहात्मोति एकबिल्वौ शिवार्पणौ।